Namaste devotees. Today it is Kamada Ekadashi. Kamada means fulfilling desires. This Ekadashi fulfills desires. So, by listening to this two-line mantra from Sri Vishnu Sahasranama today, all desires will be fulfilled quickly. Good name and fame will be obtained. Fears will be destroyed. All bad karmas and curses will be removed. Also, sorrows will be destroyed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also, comment as Om Namo Narayana. यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च न भयं क्वचिदाप्नोति। वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं। याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति। वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति।